మీరు చదువుతారా సరే अयं पुरः पुरोयमयं पुरो भुवो भुवः पुरोयमयं पुरो भुवः भुवः पुरः पुरो भुवस्तस्य तस्य भुवः पुरः पुरो भुवस्तस्य तस्य भुवो भुवस्तस्य प्राणः प्राणस्तस्य भुवो भुवस्तस्य प्राणः तस्य प्राणः प्राणस्तस्य तस्य प्राणो भौवायनो भौवायनः प्राणस्तस्य तस्य प्राणो भौवायनः भौवायनो भौवायनः प्राणः प्राणो भौवायनो वसन्तो वसन्तो भौवायनः प्राणः प्राणो भौवायनो वसन्तः प्राण इति प्राणः भौवायनो वसन्तो वसन्तो भौवायनो भौवायनो वसन्तः प्राणायनः प्राणायनो वसन्तो भौवायनो भौवायनो वसन्तः प्राणायनः वसन्तः प्राणायनः प्राणायनो वसन्तो वसन्तः प्राणायनो गायत्री गायत्री प्राणायनो वसन्तो वसन्तः प्राणायनो गायत्री प्राणायनो गायत्री गायत्री प्राणायनः प्राणायनो गायत्री वासन्ती वासन्ती गायत्री प्राणायनः प्राणायनो गायत्री वासन्ती गायत्री वासन्ती वासन्ती गायत्री गायत्री वासन्ती गायत्री जय गायत्री जय वासन्ती गायत्री गायत्री वासन्ती गायत्री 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 वासन्ती वासन्ती गायत्री गायत्रं गायत्रं गायत्री वासन्ती वासन्ती गायत्री गायत्रं गायत्री गायत्रं गायत्रं गायत्री गायत्री गायत्रं गायत्रात् गायत्रात् गायत्रं गायत्री गायत्री गायत्रं गायत्रात् गायत्रात् गायत्रं गायत्रं गायत्रादुपापुंशुरुपापुं षड्गायत्रात् गायत्रं गायत्रं गायत्रादुपापुंशुः गायत्रादुपागुंशुरुपागुं षड्गायत्रात् गायत्रादुपागुंशुरुपागुंशुरुपागुं शरुपागुं षड्गायत्रात् गायत्रादुपागुंशुरुपागुंशुरुपागुं शरुपागुं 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 त्रिवृत्रिवृतुपागुं शरुपागुं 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 त्रिवृतुपागुं शरिद्युपागुं त्रिवृत्रिवृतुपागुं शरुपागुं त्रिवृत्रिवृतस्त्रिवृतस्त्रिवृतपागुं शरुपागुं त्रिवृत्रिवृतपागुं शरिद्युपागुं त्रिवृतस्त्रिवृतस्त्रिवृतोरथन्तरगोरथन्तरं त्रिवृतस्त्रिवृत्रिवृत्रिवृतोरथन्तरगोरथन्तरं त्रिवृतस्त्रिवृतोरथन्तरं त्रिवृतस्त्रिवृतोरथन्तरगोरथन्तरा प्रजापति गृहीतया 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 प्रजापति गृहीतया
प्रजापतिगृहीतया प्रजापतिगृहीतयात्मया प्राणं प्राणं पिता प्रजापतिगृहीतया प्रजापतिगृहीतयात्मया प्राणं प्रजापतिगृहीतयेति प्रजापति प्राणं प्राणं त्वयात्मया प्राणं गृह्णामि गृह्णामि प्राणं त्वयात्मया प्राणं गृह्णामि प्राणं गृह्णामि गृह्णामि प्राणं प्राणं गृह्णामि प्रजाभ्यः प्रजाभ्यो गृह्णामि प्राणं प्राणं गृह्णामि प्रजाभ्यः प्रजाभ्यः प्रजापति प्राणं गृह्णामि प्रजाभ्यः प्रजाभ्यो गृह्णामि गृह्णामि प्रजाभ्यो यमयं प्रजाभ्यो गृह्णामि गृह्णामि प्रजाभ्योऽयं प्रजाभ्योऽयमयं प्रजाभ्यः प्रजाभ्योऽयं दक्षिणा दक्षिणायं प्रजाभ्यः प्रजाभ्योऽयं दक्षिणा प्रजाभ्यः प्रजाभ्यः दक्षिणा दक्षिणायमयं दक्षिणा विश्वकर्मा विश्वकर्मा दक्षिणायमयं दक्षिणा विश्वकर्मा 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 दक्षिणा दक्षिणा विश्वकर्मा तस्य तस्य विश्वकर्मा दक्षिणा दक्षिणा विश्वकर्मा तस्य विश्वकर्मा तस्य तस्य विश्वकर्मा विश्वकर्मा तस्य मनो मनस्तस्य विश्वकर्मा विश्वकर्मा तस्य मनः विश्वकर्मेति विश्वकर्मा तस्य मनो मनस्तस्य विश्वकर्मणं मनस्तस्य तस्य मनो वैश्वकर्मणं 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 मनो मनो वैश्वकर्मणं ग्रीष्मो ग्रीष्मो वैश्वकर्मणं मनो मनो वैश्वकर्मणं ग्रीष्मः वैश्वकर्मणं ग्रीष्मो ग्रीष्मो वैश्वकर्मणं वैश्वकर्मणं ग्रीष्मो मानसो मानसो ग्रीष्मो वैश्वकर्मणं वैश्वकर्मणं ग्रीष्मो मानसः वैश्वकर्मणमिति वैश्वकर्मणं ग्रीष्मो मानसो मानसो ग्रीष्मो ग्रीष्मो मानसस्त्रिष्टं मानसो ग्रीष्मो ग्रीष्मो मानसस्त्रिष्टं मानसो मानसस्त्रिष्टग्रीष्मे ग्रीष्मे त्रिष्टं मानसो मानसस्त्रिष्टग्रीष्मे ग्रीष्मे ग्रीष्मे त्रिष्टग्रीष्मे त्रिष्टुभ ग्रीष्मे त्रिष्टग्रीष्मे त्रिष्टुभ ग्रीष्मे त्रिष्टुभ ग्रीष्मे ग्रीष्मे त्रिष्टुभ ऐडमैडं त्रिष्टुभ ग्रीष्मे ग्रीष्मे त्रिष्टुभ ऐडं त्रिष्टुभ ऐडमैडं त्रिष्टुभ त्रिष्टुभ ऐडमैडादैडादैडं त्रिष्टुभ त्रिष्टुभ ऐडमैडा ऐडमैडादैडमैडमैडादन्तर्यामो अन्तर्याम ऐडादैडमैडमैडादन्तर्याम ऐडादन्तर्यामो अन्तर्याम ऐडादैडादन्तर्यामो अन्तर्यामादन्तर्यामादन्तर्याम ऐडादैडादन्तर्यामो अन्तर्याम अन्तर्यामो अन्तर्यामादन्तर्यामादन्तर्यामो अन्तर्यामो अन्तर्यामा पञ्चदशः पञ्चदशोऽन्तर्यामादन्तर्यामो अन्तर्यामो अन्तर्यामा पञ्चदशः अन्तर्याम इत्यन्तः यामः अन्तर्यामा पञ्चदशः पञ्चदशोऽन्तर्यामादन्तर्यामा पञ्चदशः पञ्चदशात् पञ्चदशात् पञ्चदशोऽन्तर्यामादन्तर्यामा पञ्चदशः पञ्चदशान्तर्यामादित्यन्तः यामा पञ्चदशः पञ्चदशात् पञ्चदशात् पञ्चदशः पञ्चदशः पञ्चदशात् बृहत् बृहत् पञ्चदशात् पञ्चदशः पञ्चदशः पञ्चदशात् बृहत् पञ्चदश इति पञ्चदशः बृहत् बृहत् पञ्चदशात् पञ्चदशात् बृहत् बृहतो बृहतो बृहत् पञ्चदशात् पञ्चदशात् बृहत् बृहतः पञ्चदशादिति पञ्चदश बृहतो बृहतो बृहत् बृहत् बृहतो भरद्वाजो भरद्वाजो बृहत बृहत् बृहत् बृहतो भरद्वाजः भरद्वाजो भरद्वाजो बृहत बृहत भरद्वाजऋषिर् भरद्वाजो बृहत बृहत भरद्वाजऋषिः भरद्वाजो भरद्वाजऋषिः प्रजापतिगृहीतया प्रजापतिगृहीतजऋषिः भरद्वाजो भरद्वाजऋषिः प्रजापतिगृहीतया प्रजापतिगृहीतया प्रजापतिगृहीतजऋषिः प्रजापतिगृहीतया त्वया प्रजापतिगृहीतजऋषिः प्रजापतिगृहीतया त्वया
प्रजापतिगृहीतया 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 त्वया मनो मनस्त्वया प्रजापतिगृहीतया प्रजापतिगृहीतया त्वया मनः प्रजापति गृहीतया त्वया मनो मनस्त्वया त्वया मनो गृह्णामि गृह्णामि मनस्त्वया त्वया मनो गृह्णामि प्रजाभ्यः प्रजाभ्यो गृह्णामि मनो मनो गृह्णामि प्रजाभ्यः Open my eyes. Left with open eyes. పెద్దలందరూ అక్షత వేయాలి పట్టుకోండి బ్రహ్మణో వేద అమృతేనామృతాం కురి తస్మై బ్రహ్మ చ బ్రహ్మా చ ఆయుర్కీర్తిం ప్రదాన్ దదోః దేవేనైవం ప్రణయతి బ్రాహ్మణారుషయోక్తరే బ్రాహ్మణో వై సర్వా దేవతాః సర్వాగ్రేవైనం దేవతాభిరుద్ధరతి యావదేర్వై దేవతాస్తాః సర్వా వేదవిధి బ్రాహ్మణే వసంతి తస్మాత్ బ్రాహ్మణేభ్యో వేదవిద్భ్యో దివేదివే నమస్కుర్యాన్నాస్తి కీర్తయే దేవతా ప్రీణాది आनंदरायाय सर्वस्तोमादिरात्रौत्तममहद्भवति सर्वस्याद्यै सर्वस्यजित्यै सर्वमेव तेनात्मात् सर्वं जयति अभिषोरुषाणो प्रदेवो हृदयोनिरेधि हृदं वेत्तामधुजालकव्यं विदेव पुत्रमभिरक्षताधिमम् ॐ क्रीडं वो वक्रीडं क्रीडं वश्यर्थश्चर्थो वक्रीडं क्रीडं वश्यर्थः वश्यर्थश्चर्थो वो वश्यर्थो मारुतं मारुतं शर्थो वो वश्यर्थो मारुतं मारुतं मारुतमो शर्थश्चर्थो मारुतमनर्वाणमनर्वाणं मारुतश्चर्थो मारुतमनर्वाणं मारुतमनर्वाणमनर्वाणं मारुतं मारुतमनर्वाणगोरथे शुभगोरथे शुभमनर्वाणं मारुतं मारुतमनर्वाणगोरथे शुभम् नर्वाणगोरथे शुभगोरथे शुभमनर्वाणमनर्वाणगोरथे शुभम् शुभमिति रथे शुभम्
महनीय वेदाशीर्वचन फलेन इतोधिकं महदेश्वर्याभिवृद्धिः धनकल वस्तुवाहन समर्थ्या आचन्द्रात् वंशाभिवृद्धिरस्ति भवन्तः श्रीमन्तो महान्तो तथास्तु वेदपुरुषानुग्रह प्रसाद सिद्धिरस्तु एषा सभा उत्तरोत्तराभिवृद्धिरस्तु तथास्तु सम्मङ्गलानि भवन्तु